नारायणीयपारायणम् दशकम् रासक्रीडैमून्दिरागम् स्फुरत्परानन्दरसात्मकेन त्वया समासादितभोगलीलाः असिं ममानन्दपरं प्रपन्ना महान्तमापूर्मदमम्बुजाक्ष्यः निलीयते सौमयिमयमायम् रमापतिर्विश्वमनोभिरामः इति स्म सर्वा कलिताभिमानाः निरीक्ष्य भूः राधाबिधाम् तावद जातगर्वाम् अतिप्रियाम् मुरारे भवानुपादाय गतो विदूरम् तया सह स्वैरविहारकारी तिरोहिते त्वयि जाततापाः समेता कमलाय ताक्ष्यः वने वने त्वाम् परिमार्गयन्त्यो विषादमापूर्भगवन्नपारम् हा चूतः चम्पककर्णिकार हा मल्लिके मालति बालवल्यः किं वीक्षितो नो हृदयैकचोरः इत्यादितास्त्वत्प्रवना विलेपुः निरीक्षितोऽयम् पुरो पुरोममेत्याकुलमालपन्ती त्वां भावना चक्षुषि वीक्ष्यका तापं तापम् सखीनाम् चकार त्वदात्मिकास्ता यमुना तटान्ते तवानुचक्रुः किल चेष्टितानि विचित्य भूयोऽपि तथैव मानात् त्वया विमोक्ताम् ददृशुश्चराधाम् ततः समं ता विपिने समन्तात् तमोऽवतारावधिमार्गयन्त्यः पुनर्विमिश्रा यमुना तटान्ते भृशं विलेपुश्च जगुर्गुणांस्ते तथा व्यथा सङ्कुलमानसानाम् व्रजाङ्गनानाम् करुणैकसिन्धो जगत्त्रयी मोहनमोहनात्मा त्वं प्रादुरासीरयि मन्दहासि सन्दिक्तसन्दर्शनमात्मकान्तम् त्वाम् वीक्ष्य तन्वयसहसा तदानीम् किम् किम् न चक्रुः प्रमदातिभारात् स त्वम् गतात् पालय मारुतेश नमः सर्वत्र गोविन्दनाम गोविन्द गोविन्दगोविन्द